नमस्काराः। तिङन्त विषये भूधातोः कर्तरि लटि लिटि लुटि लृटि लोटि लङि विधिलिङि आशीर्लिङि लुङि च यानि रूपाणि भवन्ति तेषां साधुत्वप्रक्रियां पूर्वपाठे भवन्तो ज्ञातवन्तः। अस्मिन् पाठे भूधातोः लृङ्लकारे सति यानि रूपाणि भवन्ति तानि साधयितुं ज्ञास्यन्ति भवन्तः। सहैव एधधातोः लटि लिटि लृटि लुटि च लकारे यानि रूपाणि भवन्ति तेषां साधुत्वप्रक्रियां ज्ञास्यन्ति। लृङ्लकारः अस्य रूपाणि पश्यन्तु। प्रथमपुरुषैकवचनान्तं पदम् अभविष्यत् इति। कथं साधुत्वं भवति पश्यन्तु। भूधातोः लिङ् निमित्ते लृङ् क्रियातिपत्तौ इत्यादि सूत्रेण लृङ् लृङ् इत्यत्र ऋङौ अनुबन्धौ वर्तेते। ल इत्यंशः अवशिष्यते, तेन भू ल इति स्थितिः जाता। ततः परं लुङ् लङ् लृङ् ष्वडुदात्तः इति सूत्रेण अडागमः भवति। अयम् अडागमः अर्थात् अत्र टकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति, तस्य लोपः इत्यनेन लोपश्च जायते, अ इत्यंशः अवशिष्यते। टित्वात् अयम् आगमः धातोः पूर्वम् एव भवति, यतोहि सूत्रमस्ति आद्यन्तौ टकितौ इति। अस्तु, तेन अभूल इति स्थितिः सञ्जाता। ततः प्रथमपुरुषैकवचनविवक्षायां लकारस्य स्थाने तिप् इत्यादेशः। तिप् इत्यत्रापि पकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा, तस्य लोपः इत्यनेन लोपश्च जायते, ति इत्यंशः अवशिष्यते, तेन अभूति इति स्थितिः। अनन्तरं कर्तरि शप् इति सूत्रेण शप् प्राप्तः। तं प्रबाद्य स्यतासि लिटोः इति सूत्रेण स्य इति प्रत्ययः मध्ये भवति। अभूस्यति इति। ततः आर्धातुकसिड् बलादिः इति सूत्रेण स्य इत्यस्य इडागमः जायते। अयमपि आगमः टित् वर्तते, अतः एव स्य इत्यतः प्राग् एव इकारः समागच्छति, तेन अभूयिष्यति इति स्थितिः सञ्जाता। ततः परम् आदेशप्रत्यययोः इति सूत्रेण दन्तसकारस्य स्थाने षत्वं भवति, तेन अभूयिष्यति इति रूपं सञ्जातं। ततः परं सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणो जायते, अभूयिष्यति इति। ततः एचो यवायावः इति सूत्रेण ओकारस्य स्थाने अवादेशः, अभवयिष्यति। अनन्तरम् इतश्चति सूत्रेण ति घटकस्य इकारस्य लोपः, अभवयिष्यत्। वर्णमेलने सति अभविष्यत् इति रूपं सिद्धम्। एवमेव तस् इत्यस्य स्थाने ताम् इति आदेशे कृते अभविष्यताम्। झि स्थाने अन्तादेशे इकारलोपे संयोगान्तलोपे च अभविष्यन्। सि इत्यस्य इकारलोपे ऋत्वे विसर्गे च अभविष्यः। थस् थ इत्यनयोः स्थाने तं त इत्यादेशयोः कृतयोः सतोः अभविष्यतम् अभविष्यत। मिप् स्थाने अमादेशे अभविष्यम्। वस्मसोः सकारलोपे अतो दीर्घो यै इत्यनेन दीर्घे कृते च अभविष्याव अभविष्याम इति रूपं सिद्धं भवति। इत्थं लृङ्लकारे सर्वत्र अडागमः भवति। शप् स्थाने स्य इति प्रत्ययः भवति, इडागमः भवति, अवादेशः भवति, मूर्धन्यषत्वं च भवति, तेन अभविष्य इत्यंशः सम्पन्नः भवति। ततः परं तस् इत्यस्य स्थाने ताम् इत्यादेशे कृते अभविष्यताम्। अभविष्य झि इति स्थाने अन्तादेशे इकारलोपे संयोगान्तलोपे च
अभविष्यन् इति। अभविष्यसि इत्यवस्थायाम् इकारलोपे पदान्तसस्य ऋत्वे विसर्गे च अभविष्यः इति रूपम्। अभविष्यथस् इत्यस्य तम् इत्यादेशे अभविष्यतम् इति रूपम्। अभविष्यथ इत्यवस्थायां त इत्यादेशे सति अभविष्यत इति रूपम्। अभविष्यमिप् इत्यवस्थायाम् अमादेशे पररूपे च कृते अभविष्यम् इति रूपं सिद्धं भवति। वस् अभविष्यवस् इत्यवस्थायां सकारलोपे अतो दीर्घो ययि इत्यनेन दीर्घे च अभविष्याव इति रूपं सिद्धं भवति। अभविष्यमस् इत्यवस्थायां सकारलोपे अतो दीर्घो ययि इत्यनेन दीर्घे च अभविष्याम इति रूपं च सिद्धं भवति। एतेषां भवद्भिः पूर्ववत् अभ्यासः कर्तव्यः। इत्थं भूधातोः कर्तृवाच्ये अर्थात् कर्तरि सर्वेषु लकारेषु यानि रूपाणि भवन्ति तेषां साधुत्वं संक्षेपेण भवद्भिः ज्ञातम्। इदानीम् एधवृद्धौ अस्य धातु अर्थात् एध धातोः सर्वेषु लकारेषु यानि रूपाणि भवन्ति तेषां साधुत्वप्रक्रियां भवन्तः ज्ञास्यन्ति। अयं धातुः वृद्धिवाचकः अनुदात्तेत् सेट् अकर्मकश्च वर्तते। अस्य रूपाणि वयं साधयामः, पश्यन्तु भवन्तः। एधते एध धातोः वर्तमाने लट् इति सूत्रेण लट् एध ल लट् मध्ये अटौ इतौ वर्तेते ल इत्यंशः अवशिष्यते इति भवद्भिः पूर्वमेव ज्ञातम्। अस्तु एध ल अस्याम् अवस्थायां तिप्तस्झि इत्यादि सूत्रेण अनुदात्तङित आत्मने पदं शेषे प्रथमः द्वे कयोर्द्विवचनिकवचने इत्यादि सूत्रैश्च प्रथमपुरुषैकवचन विवक्षायां त इत्यादेशः एध त। कर्तरि शप् इति सूत्रेण शप् प्रत्ययः भवति। शप् मध्ये शकारस्य लशक्व तद्धिते इति सूत्रेण इत्संज्ञा भवति, तस्य लोपः इत्यनेन लोपो जायते। पकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति, तस्य लोपः इति सूत्रेण लोपो जायते। अ इत्यंशः अवशिष्यते। तेन एध अ त अर्थात वर्ण संयोजने सति एध त एधत इति स्थितिः जाता। अस्याम् अवस्थायां टित आत्मनेपदानां टेरे इति सूत्रेण टेः एत्वं भवति। टी विषये भवन्तः जानन्ति यत् अचोन्त्यादि टी इति एकं सूत्रमस्ति। तदनुसारम् अचां मध्ये यो अन्त्यः सः आदिर्यस्य तट्टि संज्ञकः भवति। अतः अत्र एधत अत्र अन्तिमः अच् वर्तते अकारः, स एव टी संज्ञकः, तस्य स्थाने टित आत्मनेपदानां टेरे इत्यनेन एत्वं जायते। तेन एधते इति रूपं सिद्धं भवति। एधेते अस्य साधुत्वं पश्यन्तु। एध धातोः पूर्ववत् लटि तत् स्थाने आताम् इत्यादेशः अर्थात् प्रथमपुरुषद्विवचन विवक्षायां पूर्ववत् आताम् इत्यादेशः भवति। तेन एध आताम् इति स्थितिः संजाता। ततः कर्तरि शप् इति सूत्रेण मध्ये शप् प्रत्ययः भवति। एध अ आताम्। ततः आतोङितः इति सूत्रेण आताम् इत्यस्य यः आकारः वर्तते तस्य आकारस्य स्थाने ईय इत्यादेशः भवति। तेन एध अ ईय ताम् इति स्थितिः संजाता। पुनः अकारात् परः इकारः वर्तते, अतः आद् गुणः इत्यनेन गुणः एध ईय ताम्। ततः परं लोपोऽव्योर्बलि इति सूत्रेण यकारस्य लोपः एध ए ताम्।
वर्णसंयोजने सति एधेताम् इति रूपं जातम्। एधेताम् इत्यत्र आम् इत्यंशस्य टी संज्ञा भविष्यति। ततः टित आत्मनेपदानां टेरे इति सूत्रेण टी संज्ञकस्य आम् इत्यस्य स्थाने एत्वं तेन एधेते इति रूपं सिद्धम्। एधन्ते अस्य साधुत्वं पश्यन्तु। एध धातोः पूर्ववत् वर्तमाने लटि इत्यनेन लटि कृते तत्स्थाने प्रथमपुरुषबहुवचन विवक्षायां झ इत्यादेशः, तेन एध्य झ इति स्थितिः। झोन्तः इति सूत्रेण झकारस्थाने अन्तादेशः, एध्य अन्त। ततः परं कर्तरि शप् इति सूत्रेण मध्ये शप्, एध् अ अन्त, एध अन्त। अनन्तरम् अतो गुणे इति सूत्रेण पररूपम् एधन्त। एधन्त इत्यत्र अन्तिमस्य अकारस्य टी संज्ञा भविष्यति। ततः टित आत्मनेपदानां टेरे इति सूत्रेण अन्तिमस्य अकारस्य स्थाने ए इत्यादेशः, तेन एधन्ते इति रूपं सिद्धं संजातम्। एधसे अस्य साधुत्वं पश्यन्तु। एध धातोः लट् तत्स्थाने थास् इत्यादेशस्य, अर्थात् पूर्ववत् मध्यम पुरुषैकवचन विवक्षायां लकारस्य स्थाने थास् इत्यादेशे कृते एध् थास् इति स्थितिः संजाता। अनन्तरं कर्तरि शप् इति सूत्रेण मध्ये शप्, एध् अ थास्, एध थास्। ततः एकं सूत्रमस्ति थासः से। अनेन सूत्रेण थासः स्थाने से इत्यादेशः भवति। कृते च से इत्यादेशे एधसे इति रूपं सिद्धं भवति। एधेथे अस्य साधुत्वं पश्यन्तु। एध धातोः वर्तमाने लट् इत्यनेन लट् तत्स्थाने मध्यमपुरुषद्विवचन विवक्षायाम् आथाम् इत्यादेशः, तेन एध आथाम् इति स्थितिः। ततः कर्तरि शप् इति सूत्रेण मध्ये शप्, एध् अ आथाम्। आतो ङितः इति सूत्रेण आथाम् इत्यस्य आकारस्य स्थाने ईय इत्यादेशः, तेन एध एध ईय थाम् इति स्थितिः संजाता। ततः परम् एध अत्र आकारः अस्ति, ईय अत्र इकारः वर्तते, अतः अनयोर्मध्ये आद्गुणः इत्यनेन गुणैकादेशः, तेन एधेय थाम् इति स्थितिः जाता। ततः परं लोपोऽव्योर्बलिति सूत्रेण यकारस्य लोपः, एधे थाम्। एधे थाम् इत्यत्र अचुन्त्यादि टी इति सूत्रेण आम् इत्यस्य टी संज्ञा भविष्यति। ततः टित आत्मनेपदानां टेरे इत्यनेन आम् इत्यस्य स्थाने एत्वं भवति, तेन एधेथे इति रूपस्य साधुत्वं जायते। एधध्वे अस्य साधुत्वं पश्यन्तु। एध धातोः लट् तत्स्थाने मध्यम पुरुष बहुवचन विवक्षायां ध्वम् इत्यादेशस्य, तेन एध् ध्वम् इति स्थितिः संजाता। ततः परं कर्तरि शप् इति सूत्रेण मध्ये शप्, एध् अ ध्वम्, अर्थात् एध ध्वम्। ध्वम् इत्यत्र अम् इत्यंशस्य अचुन्त्यादि टी इत्यनेन टी संज्ञा वर्तते। अतः अम् इत्यस्य स्थाने टित आत्मनेपदानां टेरे इति सूत्रेण एत्वं, तेन एधध्वे इति रूपं सिद्धम्। इदानीम् एधे इत्यस्य रूपं साधयामः। एध धातोः वर्तमाने लट्, तस्य लटः स्थाने अर्थात् लकारस्य स्थाने उत्तम पुरुषैकवचन विवक्षायाम् ईट् इति प्रत्ययः, ईट् इत्यादेशः। इट् मध्ये इकारः अवशिष्यते इति ज्ञायते एव। एध् इ इति स्थितिः संजाता। ततः परं कर्तरि शप् इत्यनेन शप्, एध् अ इ, अर्थात् एध इ।
टित आत्मनेपदानां टेरे इत्यनेन इकारस्य स्थाने एत्वं भवति। एध ए। ततः परम् अतो गुणे इति सूत्रेण पररूपं भवति। तेन एधे इति रूपस्य सिद्धिः संजायते। एधावहे अस्य साधुत्वं पश्यन्तु। एध धातोः वर्तमाने लट्, तत् स्थाने उत्तम पुरुष द्विवचन विवक्षायां वहि इत्यादेशः। तेन एध वहि इति स्थितिः। ततः परं कर्तरि शप् इत्यनेन शप् एध अ वहि अर्थात् एध वहि। अनन्तरम् अतो दीर्घो यञि इति सूत्रेण अदन्तस्य अङ्गस्य एध इत्यस्य दीर्घः। तेन एधा वहि इति रूपं जातं। ततः परं टित आत्मनेपदानां टेरे इति सूत्रेण इकारस्य स्थाने एत्वं जातं। तेन एधावहे इति रूपस्य व्युत्पत्तिः संजाता। एवमेव एधामहे इत्यस्य साधुत्वं भवति। पश्यन्तु, एध धातोः वर्तमाने लट्, तत् स्थाने उत्तम पुरुष बहुवचन विवक्षायां महिङ् इत्यादेशे कृते एध महि इति स्थितिः। तदनन्तरं कर्तरि शप् इत्यनेन शप् एध अ महि अर्थात् एध महि। ततः परम् एध इत्यस्य अदन्तस्य अङ्गस्य अतो दीर्घो यञि इति सूत्रेण दीर्घः भवति। तेन एधा महि इति रूपं जातं। तदनन्तरं टित आत्मनेपदानां टेरे इति सूत्रेण टी संज्ञकस्य अन्तिमस्य इकारस्य स्थाने एत्वं भवति अर्थात् एकारः भवति। तेन एधामहे इति रूपस्य साधुत्वं जायते। इत्थं लटः रूपाणि भवद्भिः ज्ञातानि। इदानीं लिटः रूपाणि संक्षेपेण वयं साधयामः। पश्यन्तु, एध धातोः परोक्षे लिट् इति सूत्रेण लिट्। लिट् इत्यत्र इटौ अनुबन्धौ वर्तेते, ल इत्यंशः अवशिष्यते। एध ल इति स्थितिः। तदनन्तरम् अयं धातुः गुरुमान् वर्तते, इजादिश्च वर्तते। अतः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण एध धातोः आम् इति प्रत्ययः मध्ये भवति। तेन एध आम् ल इति स्थितिः। अर्थात् वर्णसंयोजने कृते एधाम् ल इति स्थितिः। ततः परम् आमः इति सूत्रेण लिटो लुग् भवति। तेन एधाम् इति स्थितिः संजाता। ततः परं कृञ्चानुप्रयुज्यते लिटि इति सूत्रेण लिडन्तस्य क्रीधातोः अस् धातोः भूधातोश्च अनुप्रयोगः भवति। अत्र तत्र क्रीधातोः अनुप्रयोगपक्षे रूपाणि पश्यन्तु। एधां क्री ल। ततः परम् आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रानुसारम् आम् प्रकृतेः एध धातोः आत्मनेपदित्वात् ततः परवर्तिनः अनुप्रयोगरूपक्रीधातोः अपि आत्मनेपदसंज्ञका एव प्रत्ययः भवन्ति। अतः क्रीधातोः परस्य लिटः अर्थात् लकारस्य स्थाने आत्मनेपदसंज्ञकः त इत्यादेशः भवति। तेन एधां क्री त इति स्थितिः संजाता। ततः परं लिटि धातुरनभ्यासस्य इति सूत्रेण क्रीधातोः द्वित्वम्। एधां क्री क्री त। उरत् इति सूत्रेण अभ्यासस्य ऋकारस्य स्थाने अकारादेशः अत् इत्यादेशः। अयम् अकारः ऋकारस्थाने जायमानः वर्तते। अत एव उरणरपरः इति सूत्रानुरोधेन रपरः सन् प्रवर्तते अर्थात् अर इत्यादेशः भवति इति बोध्यं। तेन एधां कर् क्री त इति स्थितिः संजाता। ततः पूर्वोऽभ्यासः इति सूत्रेण पूर्वस्य अभ्याससंज्ञा भवति। अनन्तरं हलादिः शेषः इति सूत्रेण आदिहल् शेषः। एधां क क्री त इति स्थितिः। ततः कुहोश्चुः इति सूत्रेण ककारस्य स्थाने चकारः। एधां च क्री त। तदनन्तरं
लिटस्तझयोरेषि रेच् इति सूत्रेण तकारस्थाने एष् इत्यादेशः भवति। अयम् आदेशः षित् वर्तते, अतः अनेकालषित् सर्वस्य इति सूत्रेण सम्पूर्णस्यापि तकारस्य स्थाने अयम् आदेशः भवति। तेन एधां च क्री ए इति स्थितिः संजाता। ततः परं यणि कृते एधां चक्रे इति रूपं भवति। मकारस्य अनुस्वारः परसवर्णस्य जायते, ततः एधां चक्रे इत्यस्य पदस्य साधुत्वं भवति। एवमेव क्री धातोः द्विवचने आताम् इत्यादेशे द्वित्वादिकार्ये कृते टेः एत्वे च एधां चक्राते इति रूपं सिद्धं भवति। एधां क्री झ इत्यवस्थायां द्वित्वादिकार्ये कृते झ स्थाने इरेच् इत्यादेशे यणि कृते च एधां चक्रिरे इति रूपस्य साधुत्वं जायते। थासः सेत्वे षत्वे च एधां चक्रिषे इति रूपं सिद्धं भवति। आथाम् इत्यत्र टेः एत्वे अन्यत् सर्वं पूर्ववत् कार्यं कृत्वा एधां चक्राथे इति रूपस्य साधुत्वं भवति। ध्वम् इत्यत्र इडः षिध्वं लुङ्लिटां धोङ्गात् इति सूत्रेण धस्य ढत्वे टेः एत्वे च एधां चक्रिढ्वे इति रूपं सिद्धं भवति। इट् वहि महि प्रत्ययेषु टेः एत्वे यणादिकार्ये च कृते सति एधां चक्रे एधां चक्रिवहे एधां चक्रिमहे इति रूपाणि सिद्ध्यन्ति। इत्थं क्री धातोः अनुप्रयोगपक्षे संक्षेपेण रूपाणि ज्ञातानि। अस् धातोः यदा अनुप्रयोगः क्रियते तस्मिन् पक्षे एधामास एधामासतुः इत्यादि रूपं भवति। तद्यथा अनुप्रयोग रूप अस् धातोः लिट् लिट् स्थाने तिप् इत्यादेशः तिप् स्थाने ळल् इत्यादेशः भवति। तेन एधाम् अस् अ इति स्थितिः संजाता। ततः परं धातोः द्वित्वं भवति। एधाम् अस् अस् अ हलादिशेषः भवति। अत आदेः इत्यनेन च दीर्घः भवति। तेन एधामास इति रूपं सिद्ध्यति। एवमेव द्विवचनादौ एधामासतुः एधामासुः इत्यादीनि रूपाणि सिद्ध्यन्ति। अर्थात् एधाम् अस् तस् द्विवचने तस् प्रत्ययः भवति, भवद्भिः ज्ञायते। तर्हि एधाम् अस् तस् तस् इत्यस्य स्थाने अतुस् इत्यादेशः। एधाम् अस् अतुस् धातोः द्वित्वे एधाम् अस् अस् अतुस् हलादिशेषे एधाम् अ अस् अतुस् अत आदेः इत्यनेन दीर्घे एधाम् आस् अतुस् वर्ण संयोजने एधामासतुस् सकारसरुत् विसर्गयोः कृतयोः सतोः एधामासतुः। एवमेव एधाम् अस् लिट् एधाम् अस् झि एधाम् अस् उस् धातोः द्वित्वे एधाम् अस् अस् उस् हलादिशेषः एधाम् अ अस् उस् अत आदेः इति दीर्घः एधाम् आस् उस् वर्ण संयोजनम् एधामासुस् पदांसकारस्य ऋत् विसर्गौ एधामासुः। मध्यम पुरुषे एकवचने एधाम् अस् सिप् सिप् स्थाने थल् एधाम् अस् थल् धातोः द्वित्वे एधाम् अस् अस् थ हलादिशेषे एधाम् अ अस् थ दीर्घे एधाम् आस् थ इडागमे एधाम् आस् इथ वर्ण संयोजने एधामासीथ। एवमेव एधामासथुः एधामास एधामास एधामासीव एधामासीम इत्यादीनां साधुत्वं जायते। भवद्भिः सम्यक् सविस्तरम् अभ्यासः करणीयः। इत्थं भूधातोः लिडन्तरूपाणि पूर्वमेव अस्माभिः साधितानि। तदनुप्रयोगपक्षे एधां बभूव एधां बभूवतुः एधां बभूवुः
एधाम बभूविथ एधाम बभूवथुः एधाम बभूव एधाम बभूव एधाम बभूविव एधाम बभूविम इति रूपं सिद्धं भवति। एतत् सर्वं पूर्वं साधितं वर्तते, केवलम् अत्र संयोजनं क्रियतां रूपं निष्पन्नं भविष्यति। इदानीं लुटः रूपाणि पश्यन्तु। एधिता एध धातोः अनद्यतने लुट् इति सूत्रेण लुट् लुट् इत्यत्र उटौ अनुबन्धौ वर्तेते, ल इत्यंशः अवशिष्यते। तत् स्थाने प्रथमपुरुषैकवचन विवक्षायां त इत्यादेशः, तेन एद्ध त इति स्थितिः जाता। कर्तरि शप् इत्यनेन शप् प्राप्तः तं प्रबाध्य शतासी लुटोः इति सूत्रेण तास् प्रत्ययः मध्ये जातः। एद्ध तास् त इति। अनन्तरम् आर्धधातुकसिड् बलादेः इति सूत्रेण तास इडागमः। एद्ध इतास् त इति। ततः लुटः प्रथमस्य डारौ रसः इति सूत्रेण त इत्यस्य स्थाने डा इत्यादेशः। डा इत्यत्र डकारस्य चुटु इति सूत्रेण इत्संज्ञा भवति, तस्य लोपः इत्यनेन लोपश्च जायते, तेन एद्ध इतास् आ इति स्थितिः संजाता। डित्व सामर्थ्यात् टी संज्ञकस्य आसः लोपः भवति, तेन एद्ध इत् आ इति स्थितिः संजाता। वर्ण सम्मेलने सति एधिता इति रूपस्य साधुत्वं भवति। एवमेव लुटि सर्वत्र शप् स्थाने तास् प्रत्ययः भवति, इडागमश्च भवति, तेन एधिता इत्यंशः संजायते। अनन्तरम् आताम् इत्यादेशे कृते, अर्थात् एवमेव एद् धातोः लुटि सर्वत्र मध्ये तास् प्रत्ययः भवति, इडागमश्च भवति, तेन एधितास् इति स्थितिः संजायते। ततः परं प्रथमपुरुषद्विवचन विवक्षायाम् आतामि कृते एधितास् आताम् इत्यवस्थायां लुटः प्रथमस्य डारौ रसः इत्यनेन सूत्रेण आताम् इत्यस्य स्थाने रौ इत्यादेशे रीच इति सूत्रेण तास् घटकस्य सकारस्य लोपे च कृते एधितारौ इति रूपं सिद्धं भवति। एवमेव एधितास् झ इत्यत्र झ स्थाने रस् इत्यादेशे रीच इति सूत्रेण सलोपे च पदान्तस्य सकारस्य रुत् विसर्गयोः कृतयोः सतोः एधितारः इति रूपं सिद्धं भवति। थास् स्थाने अर्थात् एधितास् थास् इत्यत्र थासः से इति सूत्रेण थासः स्थाने से इत्यादेशे तासस्त्योर्लोपः इति सूत्रेण थासः सकारलोपे एधितासे इति रूपम्। एधितास् आथाम् इत्यत्र टेः एत्वे एधितासाथे इति रूपम्। एधितास् ध्वम् इत्यत्र धीच इति सूत्रेण तासः सकारस्य लोपे एधिताध्वे इति रूपम्। एधितास् ध्वम् इत्यत्र धीच इत्यनेन तासः सकारस्य लोपे टेः एत्वे च कृते एधिताध्वे इति रूपम्। एधितास् ई इत्यत्र टेः एत्वे ह एति इति सूत्रेण तासः सकारस्य हकारे कृते एधिताहे इति रूपम्। वहि महिङ् इत्यत्र टेः एत्वे एधितास्वहे एधितास्महे इति च रूपं सिद्ध्यति। लिटि एद् धातोः यानि रूपाणि भवन्ति तेषां साधुत्वं पश्यन्तु। एद् धातोः लिट् शेषे च इति सूत्रेण लिट् लिट् इत्यत्र ऋटौ अनुबन्धौ वर्तेते, ल इत्यंशः अवशिष्यते। तत् स्थाने पूर्ववत् प्रथमपुरुषैकवचन विवक्षायां त इत्यादेशः, तेन एद् त इति स्थितिः। अनन्तरं कर्तरि शप् इति सूत्रेण शप् प्राप्तः, तं बाधित्वा शतासी लिटोः इति सूत्रेण स्य इत्यादेशः, स्य इति प्रत्ययः मध्ये जातः। एद् स्य त। आर्धातुकसिड् बलादेः इत्यनेन इडागमः। एद् इस्य त। आदेशप्रत्यययोः इति सूत्रेण षत्वम्। एद् इष्य त।
टित आत्मनेपदानां टेरे इति सूत्रेण टिसंज्ञकस्य अन्तिमस्य अकारस्य स्थाने एत्वं वर्णसंयोजनञ्च तेन एधिष्यते इति रूपं सिद्धं भवति। एवमेव एध धातुः लृटि कृते तत्स्थाने आताम् इत्यादेशे मध्ये स्य प्रत्यये इडागमे षत्वे च कृते एधिष्य आताम् इत्यवस्थायाम् आकारस्य ईय इत्यादेशे गुणे यलोपे टेः एत्वे च एधिष्येते इति रूपं सिद्धं भवति। एधिष्य झ इत्यत्र झ स्थाने अन्तादेशे पररूपे टेः एत्वे च एधिष्यन्ते इति रूपं सिद्धं भवति। एधिष्य थास् इत्यत्र थासः से इत्यादेशे एधिष्यसे इति रूपं सिद्धं भवति। एधिष्य आथाम् इत्यत्र आकारस्य इयादेशे गुणे यलोपे टेः एत्वे च एधिष्येथे इति रूपं सिद्धं भवति। एधिष्य ध्वम् इत्यत्र टेः एत्वे कृते एधिष्यध्वे इति रूपं सिद्धं भवति। एधिष्य इट् इत्यत्र टेः एत्वे पररूपे च एधिष्ये इति रूपम्। वहि महिङ् इत्यत्र अतो दीर्घो यञि इत्यनेन दीर्घे कृते टेः एत्वे च कृते एधिष्यावहे एधिष्यामहे इति रूपं च सिद्ध्यति। इत्थम् अस्मिन् पाठे भवन्तः भूधातोः लृङि एधधातोः लटि लिटि लुटि लृटि च रूपाणि साधयितुं ज्ञातवन्तः। अस्य धातोः लोटि लङि विधिलिङि आशीर्लिङि लुङि लृङि च रूपाणि साधयितुम् अग्रिमे पाठे भवन्तः ज्ञास्यन्ति। तावत् अलम्। धन्यवादः।